सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः दीक्षाम्याः श्यामः वर्णः स्वरः मात्रावधं सामसन्धानः विद्युत्तस्वीशाभ्यायः सहनौ यशः सहनौ कर्मवत्तरम् अदारस्सकुंहिताया उपनिषदं व्याख्यास्यामः मलस्वरविकरणेषु अनिलोमविद्यौ निशमविविद्यमविप्रजमध्यात्मम् नामः सकुंहिता इत्याशक्ष्यते अतादिलोकम् पृथिवीपूर्वरूपम् उत्तररूपम् आकाशसन्धिः वायुसन्धानम् विद्यदिलोकम् अदादिज्योतिषम् अग्निपूर्वरूपम् उत्तररूपम् आवसन्धिः वैद्युतसन्धानम् विद्यदिज्योतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्देवायुत्तररूपम् विद्यासन्धिः प्रवचनम् सन्धानम् विद्यदिविद्यम् अदादिप्रजम् मातापूर्वरूपम् विधोत्तररूपम् प्रजासन्धिः प्रजननगम् सन्धानम् विद्यदिप्रजम् अदाध्यात्मम् अधराहनपूर्वरूपम् उत्तराहनरुत्तररूपम् वाक्सन्धिः विद्वासन्धानम् वीर्यध्यात्मम् विधिमामहासकुंहिताः य एव वेदामहासकुंहितां व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवक्षसेनान्नाद्येन सुमध्येन लोकेन यच्छन्दसां वृषभो विश्वरूपः चन्द्रोऽभ्यो महतात् सम्बभूव समेन्द्रो मेधया शृणोतु अमरस्य एव धारणो भूयासं शरीरं मे विसर्जनं धिक्त्वा मे मधुमतमः कन्नाभ्यां भूरिविद्रुभं गणनकोशो निमेधया विहितः श्रुतं मे गोपाय आवहन्ति विदन्धाना पूर्वाणा धीरमात्मनः मासभूमिमगाभस्य अन्नपाने सर्वदा ततो मे क्रियमामः लोमसां वसुभिः सह स्वाहा आयन्तु ब्रह्मचारिणः स्वाहा यशोचनेशानि स्वाहा श्रेयान्वस्यदोषानि स्वाहा तन्वावह प्रविशानि स्वाहा समावह भगविषः स्वाहा तस्मिन् सहस्रशाके दिवगाहं दयुर्ये स्वाहा यदा प्रवतायन्ते यदा मासाहर्जनम् एवं मां ब्रह्मचारिणः नादरायन्तु सर्वदा स्वाहा प्रतिवेशो विभ्रमाभद्यस्व भूर्भुवस्सु परिदिवाहेनात्रिस्मो व्याहृतयः तासामुभस्मैताञ्जधत्ते माघासमस्य प्रवेदयत् महैः तब्रह्म सहात्मा अङ्गान्यन्यादेवताः
आकाशः अस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण धातुके यैषस्तनैवावलम्बते चेन्द्रयोनिः यत्रासौ शान्तो विवर्तते यथावोक्ष्यशीर्षकाले भूरित्यग्नौ प्रतिष्ठते भुव इति वायो सुव इत्यादित्ये अह इति ब्रह्मणि आप्नो विश्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिश्चक्षुष्पतिः श्रोत्रभविर्विज्ञानपतिः एतत्तमो भवति आकाशशरीरं ब्रह्म सत्यात्मा प्राणानामं मनमानन्दम् शान्ति समृद्धममृतम् इति प्राचीनयोग्योपास्म पृथिव्यन्तरिक्षं ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मम् प्राणो ज्ञानो मानवुदानस्समानः सत्श्रोत्रं मनोवाक्तके वक्सन्महापुं जग्वस्नाभास्ति मध्या एतदधिविधाय ऋषिरवोचत् आन्तं वाहितपुं सर्वम् आद्येनैव पान्तग्शृणोतीति ओमिति ब्रह्म ओमिति सर्वम् ओमित्येतदनुकृतिहत्मवाप्यो श्रावये याश्रावयन्ति ओमिति सामानि गायन्ति ओहुं सोमिति शस्त्राणि सपुंसन्ति ओमित्यद्वर्योर्प्रतिग्रहं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति युगञ्जस्वाध्याय प्रवचने च सत्यञ्जस्वाध्याय प्रवचने च तपस्यस्वाध्याय प्रवचने च महस्यस्वाध्याय प्रवचने च समस्यस्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अदितयस्य स्वाध्याय प्रवचने मानुषञ्च स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजातिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीकरः तपैति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने एवेति नामो मौद्गल्यः तद्विदवः अहं ऋष्यश्वरेरिव कीर्तिरेव ऊर्ध्वपवित्रो वाजिनीव स्तम्भमस्मि द्रविणपुंसवक्षसं सुमेधा अमृतोक्षितः इति त्रिरङ्गार्वेदानुवचनम् वेदमनुराचार्योवासिनमनुशास्ति सत्यं वद तन्मज्जर स्वाध्यायः